शुभाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ध्रे च हनीयसे च नमो वृक्षेभ्यो हरिदेवेभ्यो नमस्काराय नमः शम्भवे च योगवे च नमः सिंहराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः श्रीशाय च सूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाज्याय च नमः शिष्याय च भेन्याय च नमस्य गत्याय च प्रवाक्याय च नमः